महोदय हरि ओम् सर्वेभ्यः। सर्वे कृपया म्यूट भवन्तु। या कुन्देन्दुतुषारहार धवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसार परमाम् आज्ञाजगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदाम् जाड्यान्धकारापहाम्। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेषां स्वागतम्। गतवर्गे अस्माभिः श्चुत्वम् इति सन्धिं स्वीकृत्य अस्माकम् अध्ययनं कृतवन्तः। किं नाम श्चुत्वं? कः वदति? श्चुत्वम् इत्युक्ते किम्? अहं वदामि। अन्वित भवन्तु सर्वे अन्वित भवन्तु। सकार तवर्गानां स्थाने तलबे श च वर्गानां स्थापनं परिवर्तनं इष्टुत्वं भवति। कदा भवति? यथा कदा भवति? प्रथमे अन्तिमे वर्णे यदा सकारः तकारः तकार वर्णः अस्ति, वर्गाणां व्यञ्जनानि अस्ति, तत् शकार च वर्गाणां व्यञ्जनं परिवर्तनं भवति, क्रमेण परिवर्तनं भवति। अस्तु, भवती यद् उक्तवती सकार तवर्गवर्णानां क्रमेण तालव्य शकार चवर्गेषु वर्णेषु परिवर्तनं भवति। परन्तु कारणं किं? कदा भवति? योग्य शकार चवर्गाभ्यां योगे महोदय। योगे वा स्तोः शकार चवर्गाभ्यां योगे। योगे, दिस इज वेरी एसेंशियल टू रिमेंबर। चवर्गाभ्यां योगे सकारस्य शकारः तवर्गस्य शकारः चवर्गस्य वर्गे योगे तवर्गस्य क्रमात् चवर्गः भवति। उत्तमम्। यदा योगं भवति चवर्गः आदेशः भवति। चवर्गः श्चुः, स्तु एंड श्चुः इति अस्माभिः द्रष्टव्यं भवति। किं नाम स्तु? कुमुद भगिनी वदतु, स्तु इत्युक्ते किम्? स्तु इत्युक्ते सकार तवर्गाणां व्यञ्जनानि। कथं जानीमः तु इत्युक्ते तकार तवर्ग अस्ति? तु इत्युक्ते संक्षिप्ताक्षरम् अस्ति। तु इत्युक्ते तवर्गीय व्यञ्जनानि। कथं जानीमः? How do we know that tu means tavarga? उच्चारण स्थले वयं पठितवन्तः।
उदितः पूचु टु तु पु इत्युक्ते किम्? इति पूचु उदितः टु तु पु एते उदितः। उदितः यदा उदितः सन्ति तर्हि कु इत्युक्ते गवर्गः, चु इत्युक्ते चवर्गः, टु इत्युक्ते टवर्गः। तथा क्रमेण भवति। महोदय चु, अत्र चु, टु, तु, पु। वदतु। चु इत्युक्ते शकार तथा चवर्गस्य समाहारद्वन्द्वो भवति वा महोदय? शकार तथा चवर्गः अपि समाहारद्वन्द्वः। समासपदं ऐदर् वा? अपि। समासपदं भवति वा महोदय? समस्तपदमेव। समस्तपदमेव। So what we are trying to say, stu and stew. First we have to understand stu is danta sakara and tavarga, stew talavya shakara and chavarga. Kada yogena, yogena iti लिखितमस्ति, योगेन श्चुना, श्चु इत्यस्य तृतीया विभक्ति, योगे तृतीया इति सूत्रमस्ति। तृतीया विभक्ति योगे सह साकं सार्धं समम् इति योगे यदा भवति तत् तृतीया विभक्तिः भवति। यदा सकार अथवा दन्त सकार अथवा तवर्गः तालव्य शकार अथवा चवर्गेन सह चवर्गस्य वर्णेन सह आगच्छति तदा परिवर्तनं कुत्र भवति? सर्वदा तालव्य दन्त सकार तवर्गस्य वर्णस्य एव भवति। किमर्थं भवति? सूत्रं किमस्ति? स्तोः, श्चुना, श्चुः, स्तोः, श्चुना, श्चुः। अत्र स्तोः इत्युक्ते षष्ठी एकवचनं, षष्ठी एकवचनं, षष्ठी स्थाने योगा इति लिखितम्। यत् किमपि परिवर्तनं भवति स षष्ठी विभक्त्यान्त पदं तस्मिन्नेव भवति। अस्तु, इदानीम् आदेशः कस्यां विभक्तौ भवेत्? आदेशः in which विभक्ति? प्रथमा। उत्तमं। तर्हि प्रथमा इत्युक्ते प्रथमा विभक्ति। गुरु शब्दं पश्यतु। गुरु, गुरुः, श्चुः। अस्तु, स्तोः षष्ठी एकवचनं, श्चुः प्रथमा एकवचनं। इदानीं तृतीया, श्चुना तृतीया। योगेन अर्थं किम्? आदौ अपि भवेत्, परमपि भवेत्। आदौ अस्माभिः किं दृष्टं? यत् जष्ट्वम् अस्माभिः अधीतम् अथवा चर्त्व सन्धिम् अस्माभिः अधीतं, तर्हि किं दृष्टं? झलवर्णे परे यदा कोऽपि खरवर्ण आगच्छति तर्हि परिवर्तनं भवति। झलवर्णे परे, so झलवर्ण has to be before and then followed by the kharvarna, then the parivartan happens in the jhal. Similarly, in the ante, the jhal has to be at the end. But here there is no end or beginning. It can be at the end, it can be at the beginning. Two. It just like like a reactant and is affecting the reaction. If it comes with a contact with the danta sakara tavarga, the stew is so powerful that is affecting a reaction immediately, whether it is in the back or whether it is in the front. So that is very essential to understand. And it's a very easy sandhi. And everyone knows, by the way, but still, because it's a part of our sandhi session, so we are just going through it. सर्वैः द्रष्टुं शक्यते वा? आं महोदय, दृश्यते। दृश्यते।
दृश्यते स्तोः षष्ठी एकवचनं, श्चुना तृतीया एकवचनं, श्चुः प्रथमा एकवचनम्। इदानीं किं कर्तव्यम् अस्माभिः? पूर्वमपि भवेत्, परमपि अपि भवेत् इति आवश्यकं नास्ति। कुत्र भवितव्यम् इति आवश्यकता नास्ति। इदानीं पश्यन्तु, अत्र कोष्टकं पश्यतु। किं लिखितमस्ति अत्र? पूर्ववर्ण अथवा परवर्ण। दन्तसकार तवर्ग, परवर्ण अथवा पूर्ववर्ण, तालव्य शकार तथा चवर्ग। आदेशः कः? सर्वदा तालव्य शकारः एंड चवर्ग। परिवर्तनं दन्तसकार तवर्ग वर्णस्य एव भवति, अन्य कुत्रापि न भवति। So in the last class I given an example. If I hit my foot on an X, or X hits me on my foot, ultimately my feet is going to be cut, right? It doesn't happen whether it is I am putting my foot on it or the X is falling on my feet. So the parivartanam is happening always in the shashtyantam padam. So danta sakara तथा तवर्गस्य वर्णस्य एव परिवर्तनं भवति। उदाहरणानि पश्यामः। हरिस् क्षेते, हरिस् अत्र दन्तसकार अस्ति, तस्य तेन योगेन क्षेते इति शकारादि शब्दः अथवा शकारादि प्रत्ययः अस्ति, पदम् अस्ति। किं भवति? दन्तसकारस्य तालव्य शकारे परिवर्तनं भवति। हरिष् क्षेते इति, हरिष् क्षेते। अत्र स्तु अस्ति, अत्र श्चु अस्ति। परिवर्तनं, reactant is coming in contact with another reactant, so immediately the reaction happens and the shchutvam, reaction means shchutvam happens, and but the reaction happens only, the changing happens only in the case of danta sakara and tavarga. It changes. हरिष् क्षेते। पुनः पश्यतु, इदानीम् अस्माभिः द्रष्टव्यं भवति, अत्र दन्तसकारः पूर्ववर्ण अस्ति, तालव्यशकारः परवर्ण अस्ति। अत्र पश्यन्तु, अत्र चवर्गवर्णः पूर्वमस्ति, तवर्गस्य वर्णः परे अस्ति, तत्रापि परिवर्तनं भवति। राज प्लस नः नकारस्य ञकारादेशः, चछ जज ञ तथ दध न, नकारस्य ञकारादेशः राज्ञः इति। जकार आदौ अस्ति, तस्मादनन्तरं स्तु वर्णः अस्ति, तत्रापि परिवर्तनं भवति। स्तु इत्यस्मिन्नेव परिवर्तनं भवति। So the changes happen whether the talavya shakar or chavarga happens in the before or at the end, or the next varna, but the parivartanam or the changes is affecting only in the case of danta sakara as or chavarga varna. एतावत् सर्वे अवगन्तुं शक्यन्ते खलु? आमाम्। आम्। इदानीं पश्यामः, रामस् चिनोति, चिनोति टु प्लक्, पुष्पाणि चिनोति, रामस् चिनोति। अत्र दन्तसकारः अस्ति पूर्ववर्ण, तस्मात् अनन्तरं परवर्ण अस्ति चवर्गस्य प्रथमवर्ण चकारः। परिवर्तनं कुत्र भवति? कुत्र भवति?
सकारस्य स्थाने। परिवर्तनं भवति सकारस्य स्थाने किम् आदेशः कः आदेशः श चकारमेव दन्तसकारस्य स्थाने तालव्य तालव्यषकार आदेशः अतः रामश्चिनोति इति पदम् रामश्चिनोति अस्तु सत् अधिकं चित् सच्चित् तकारः अस्ति पूर्ववर्ण तस्मादनन्तरं चवर्गवर्ण अस्ति परिवर्तनं तवर्गे तवर्गवर्णे एव भवति च सच्चित् तकारस्य चकारादेशः क्रमानुसार महोदय परसवर्ण इति कर्तुं शक्नुमः वक्तुं शक्नुमः परसवर्ण कब होता है अनुस्वार के टाइम में होता है अभी तो अनुस्वार नहीं दिख रहा आपको महोदय अनुस्वारस्य यही परसवर्णे ये सूत्र है शार्ङ्गिं जयः शार्ङ्गिं जयः अत्र नकारः अस्ति तवर्गस्य वर्णः तस्मात् अनन्तरं चवर्गवर्णः पुनः तत्र नकारस्य ञकारादेशः शार्ङ्गिं जयः इति So it doesn't matter whether the Taravya, Shakar or Chavarga is there happening in the before or in the later Varna, doesn't matter. But the change happens only in the place of Danta Sakara as well as on Tavarga Varna. Ramas Chhatraha. Ramas Chhatraha. किं भवति महोदय सुजाता महोदय हाँ कृपया विवृणोतु रामश्छात्रा का नीचे का कौन सा बना आप रामस छात्र को ही इसको विवरण दीजिए कैसे होगा हाँ रामश्छात्रः सकारस्य स्थाने शकार तालव्य शकार आगच्छति परवर्णे च वर्ग अस्ति तो रामश्छात्रः भवति उत्तमं रामश्छात्रः भवति सुहृत् जगाम सुहृत् जगाम भगिनी वदतु इदानीं दकार अस्ति तृतीय वर्ण तकारस्य तृतीय वर्णः तेन कारणेन ज अस्ति अनन्तरं प्रथमवर्णे ज प्रथमवर्ण अस्ति वा न परिवर्तनं दकार स्थाने भवति जकार भवति पुनः एकवारं विवृणोतु सुहृदत् दकारः तकारस्य तृतीय वर्ण अस्ति तथा द अतः कस्य तृतीय वर्णस्य तवर्गस्य तृतीय वर्णः अस्ति अतः चकारस्य तृतीय वर्णः परिवर्तनम् आदेशः भवति चवर्गस्य तृतीय वर्ण चवर्गस्य तृतीय वर्ण आदेशः भवति योगं भवति अनन्तरं परिवर्तनं भवति सुहृत् जगाम सुहृत् जगाम मनश्चित्तं सोमशेखर महोदय भवान् वदतु विवृणोतु कृपया महोदय मनस् अत्र पूर्वपदान्ते सकारः अस्ति ष्टोः स्थाने परे श्चुः वर्णः अस्ति चकारः अत्र सकार स्थाने अतः तालव्यषकारस्य आदेशः भवति मनश्चित्तम् इति भवति रूपम् उत्तमम् इदानीं शकारे परे यदा सकारः इत्यस्य उदाहरणानि न सन्ति यतोहि झल् वर्णे परे शकारस्य षत्वं भवति वयम् इदं सूत्रम् अग्रे पठिष्यामः भ्रश्च भ्रश्च सृज मृज जरा राज राज भ्राज छशां साक्षः इति सूत्रं भवति So these are all dhatus and those are ending with chakara, chakaranta and shakaranta dhatus.
they will be converted to shakaranta. So this is a sutra. Will be converted to shakar, murdhanya shakara. So chavarga varna. मूर्धनि एकं प्रश्नं पृच्छामि वदतु. यः अहम् एक उदाहरणं दृष्टवती परन्तु अहं चिन्तयामि सम्यक् अस्ति वा न पश्यन् शृण्वन् सोहोशुनास्तु अप्लै भवति एव. भवितुं शक्यते न आम् पश्यै शृण्वन्. पश्यन् यैन् नकारस्य ञकार भवति पश्यै शृण्वन्. सम्यक् अस्ति प्रथम नकार अस्ति तो गीता भगवद्गीतायाः एव भवति. हाँ पंचमध्ये अस्तु अस्तु धन्यवादः. अत्र चवर्गे वर्ण प्लस सकारः उदाहरणं न भवति यतोहि झल् वर्णे परे चवर्गीय वर्णस्य चोः कुः इति सूत्रेण कुत्वं भवति. तो चवर्गस्य वर्णस्य कवर्गः आदेशः भवति चोः कुः इति सूत्रेण. So these are different type of conditions where this is we are not finding this type of sandhi happening because this like bhrasja is making the shakara into shakara. So it is then the sakara is not there. Now there are some places where the chavarga is converted to kakara, kavarga. So accordingly, that you will not find the examples of chavarga varna following by a danta sakara. For example, vach plus su, vak plus su, atra chakarasya kakaradesha is by choho kuhu iti sutram. Then vaksu, rajastvam. I had explained this particular this thing. Someone had asked me in the last class. I had given a detailed explanation of this. Okay, and vakshu is the shatvam bhavati. Tatra sakarasya murdhanya shakara adesha bhavati. Adesha pratyayayoho iti sutrena. This sutra we will study sometime later. महोदय परे इत्युक्ते किं लेफ्ट साइड राइट साइड आफ्टर राइट साइड आफ्टर धन्यवादः उदाहरणानि वयं पश्यामः तवर्गवर्णः प्लस तालव्यषकार सूरत प्लस शेते सूरज shete. Now here you see that there is a first is converted and then it's converted to chatvam. First is a shtutvam and then chatvam. Suraj shete and suraj shete. Can anyone explain this? How does it happen? सूरत योगे शेते इज जस्तव संधि प्रथम भवति. नहीं, जस्त तो ऑलरेडी है, जश वर्ण तो है ऑलरेडी. सूरत देखिए दकार है, वो तो ऑलरेडी तृतीय वर्ण है. हाँ न चुत्वम भवति. दकारस्य स्थाने च वर्गीयस्य तृतीय वर्ण आगच्छति. तो सूरज शेते भवति. तदनन्तरं जकारस्य स्थाने च वर्ग आगच्छति. तो इसको क्या बोलना नहीं, जकार से च वर्ग नहीं आता है पूरा. ध्यान से देखिए सूत्र क्या, चत्वम का सूत्र क्या है? खरीच. हाँ खरीच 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 सूत्र में खर वर्णे परे. अत्र पश्यतु जकारस्य परे खर वर्ण अस्ति शकार. हाँ अनेन चर्त्वं भवितुम् अर्हति अत्र. हाँ because it is a khar varna, it is affecting a chartvam also.
So what is the conclusion here? By default, Jashtvam will happen. If it is at the end of a padam, it's a Jashtvam will by default happen. Then we have to see what is the next word, next letter. If it is a Khar Varna, so we have to first see whether it is the first letter is it Danta Sakara or Tavarga, and the second letter, the letter following is following under the Shtuhu. If it is not following under the Shtuhu or Chavarga Talavashakara Nasti, then direct Chartvam. But Khar Varna Asti, then Chartvam. But if it is Chutvam, Shtuhu, then you have to first convert it into Danta Murdhanya Talavashakar as well as into Chavarga Varna, and then convert that Chavarga Varna into the first letter of the Chavarga. Sure. First letter of the Chavarga. So accordingly, Jakara, we first converted Dakara into Jakara by Shutvam. Ek nimisham. Dakara into Jakara by Shutvam. And now the Jakara is converted to first letter of the Chavarga for Chartvam. Chartvam makes first letter. तो तृतीय वर्ण अस्ति अत्र पश्यन्तु हाँ। दकारः तृतीय वर्ण अस्ति। हाँ, तो जकार भवेगा। हाँ, उसका जब श्रुत्वम करेंगे हाँ, तो चवर्ग का तृतीय वर्ण लेना है हम लोग को। हाँ, कॉरस्पॉन्डिंग लेटर्स। हाँ, तो चवर्ग का च, छ और ज। सबसे पहले सूरज शेते आएगा। हाँ, अब देखना है शेते वो कौन शकार है, वो कौन सा वर्ण है। खर वर्ण है, कर्कश वर्ण है। तो हमको कर्कश वर्ण होने से और क्या हो सकता है संधि? चत्व हो सकता है। तो चत्व क्या बोलता है? जब झल के बाद में वो भी खर वर्ण हो, तो खर वर्ण से जो झल का चर वर्ण वर्गीय व्यंजन का चर आदेश होता है। तो जो वर्गीय व्यंजन है वो वर्ग का प्रथम वर्ण आदेश होता है। तो नीचे भवान का च वर्गस्य पंचम वर्ण भवति, तदनंतरम शेते अपि अस्ति, तो वहाँ चर्त्वम क्यों नहीं हुआ, ये नहीं समझा। चर्त्वम कहाँ से होगा? ये चर्त्व का नियम क्या है? आप शांति से सोचिए। झल वर्ण है, झल वर्ण में कौन से वर्ण आते हैं? ओके ओके, ये पंचम वर्ण है। हाँ, हाँ। ओके, चतुर्थस। झल चतुर्थ, तृतीय, द्वितीय, प्रथम। हाँ, पंचम वर्ण तो नहीं है, तो झल वर्ण के स्थान पे तो नहीं आदेश होगा चर्त्व। ठीक है ना? भवानी भगिनी, भवत्याः प्रश्नः अस्ति वा? आं महोदय, सुहृत् योगशेते पुनः विवरणस्ति वा? सुहृत् अधिकं शेते, अत्र दकारः पूर्ववर्ण अस्ति, तालव्य शकारः परवर्ण अस्ति। इदानीं किं द्रष्टव्यम् अस्माभिः? आदौ किं कर्तव्यम्? If it is a Jashtva, then Jashtva will happen first. Now there is no, it's already Jashtva, Jashtvarna is already at the end. Now the second one is the Shutvam. We have to see the following letter or the letter before is anywhere is a Dantasakar or Stu or Stu. Whether this is a combination of Stu and Stu. If it is combination of Stu and Stu, we have to effect the Shutvam first. So we are effecting the Shutvam first, making Suraj Shete. Dakarasya Tritiya Chavargasya Tritiya Varna Jakara. Idanim Shete. Shete is a Khar Varna, Shakara. So we converted Jakara into the first letter of the Chavarga, which is a Chakara. So Suraj Shete. धन्यवाद धन्यवाद। अन्येषां कोऽपि प्रश्नः अस्ति वा? शकारे परे यदा तवर्गः अस्ति तर्हि श्चुत्वं निषेधः अस्ति। सूत्रमस्ति शात् इति एव वयं पश्यामः। शात्। इदानीं उदाहरणानि वयं यदा पश्यामः, प्रश्
प्लस नः प्रश्नः तत्र नकारस्य यकारः न भवति नकारस्य यकारः न भवति यत् किमर्थं षकारः अस्ति अत्र ordinarily it should affect a shtutvam but because of the sutram called shat it is affecting a pause. It is a badhaka sutra of the just shtutvam. So first we have to see whether it is a shtutvam is happening or not. Then we have to see what are the badhak sutras are there. Whether it is falling under that badhak sutra or any particular condition. If it is there, so we have to first apply the badhak sutra and then go ahead with the shtutvam. Okay. तत्र चवर्गवर्णः प्लस तवर्गवर्णः मेलनमेव संयोग एव भवति महोदय किमर्थं संयोगः नकारस्य यकारः भवति खलु नकारस्य ञकारः भवति प्रश्नः मध्ये संयोगः प्रश्नः तत्तु संयोगः एव यथा हलावर्णः भवति द्वयोः मध्ये संयोगः परन्तु अत्र पश्यतु प्रश्नः गच्छति इदानीं यज्ञः अत्र षकारः नास्ति परन्तु चवर्गः अस्ति तस्मादनन्तरं तवर्गः अस्ति वर्णः अत्र तु भवितव्यमेव तर्हि नकारस्य ञकारादेशः पञ्चमवर्णः चवर्गस्य यज्ञः ज्ञ इज अ संयुक्त वर्णः यज्ञः अवगम्यते वा आमाम् आं महोदय अवगतम् इदानीं यदा मृदुव्यञ्जनं परे भवति तत्र जष्ट्वम् अपि भवितव्यं श्चुत्वम् अपि भवितव्यम् if there is a scope of for example we have learned jashtvam so if it is followed jhal varna followed by swara or mriduvyanjana so the jashtvam is heard jashtvam happens always but if it is followed by khar varna the jashtvam is converted back to char varna so that means it is not allowing the jash to pass. But if it is swara or a mriduvyanjanam, it is allowing the jashtvam to pass. So we can hear the jashvarna. Now here just see the example sadjanaha. Tavargaha varna asti, chavargasya varna asti. Adau kim kartavyam sat tatra jashtvam bhavati. Sadjanaha. Sadjanaha. तदनन्तरं श्चुत्वं सज्जनः so first tavargasya tritiya varna dakara sadjanaha then dakarasya corresponding conversion into sajjanaha chavargasya tritiya varna sajjanaha shutvam. Avagachanti va? आमाम् Those who are not keeping the videos on, at least say yes or no. To Yes, otherwise, I will go because I don't know whether you understand or not. This understood. This understood. अवगतं भवति Astu. Sarit zashaha. Sarit zashaha. Za is which letter? Padmavati Bhagini. Udaharanam कृपया विवृणोतु. Sarit zashaha. किम अस्माभिः कर्तव्यम्? What is your question, sir? Sarit Jashaha. Ja is fourth letter. Fourth. So Which varga? Hashvarna. Which varga? No. Ja, fourth, no, sir. That is there, but which varga? It is not. It is nothing to do with the Of course it is there. Otherwise, how will the sandhi happen? Ja, no, sir. Yeah, ja. Sorry.
Correct. So Chavarga. yeah. Fourth letter of So which Sarit, varna, which varga, sorry, so it says Chavarga. First always Dashram happens. So Sarit became Sarit. Then fourth is sitting there. So fourth is here equal to Dakarasya fourth is the dha, it will come. So Sarit. No, what is changing here? So mind that we are not changing the Chavarga varna, we are changing only the Tavarga varna. Yeah, So, what a fourth letter of. why fourth? Sarit is Oh, converted to that is the Sarid. third letter. Sorry. Third letter. Suddenly We confused. have to change it to the third letter. Correct. This is third letter, so it will become Jakaram. Yes. Ja. Okay. Sarid Jashaha. Jashaha. Yes, sir. अवगम्यते वा? Yes, sir. Yes. इदानीं श्चुत्वनिषेधः कदा भवति? यदा अस्माभिः पूर्वं दृष्टं षात् इति कश्चित् किञ्चित् सूत्रमस्ति। अत्र पश्यन्तु, श्चुत्वं पदान्ते अपि भवति, पदमध्ये यदा प्रकृतिप्रत्यययोजनेन अपि भवति। यदा राज प्लस ना राज्ञा, अत्र नकारस्य ञकारादेशः, याच प्लस ना, अत्र नकारस्य यकारादेशः याज्ञा इति, यज प्लस नः यज्ञः. This is changing because of this purva varna. The Chavarga is at the purva varna, making a change in the Tavarga. Okay, but here we have to find that we are not seeing any examples of Shakara in the Purva Varna and Tavarga at the Paravarna, because it cannot happen. Shakarat parasya Tavargasya varnasya shchutvam na bhavati. Shat iti kinchit sutram asti. 8444 sutranam sankhya. अनेन वयम् उदाहरणानि प्राप्नुमः. प्रश् प्लस नः प्रश्नः, विश् प्लस नः विष्णः. ओके, अग्रे गच्छामः. यांश. अस्तु महोदय. I will post my PDF today. You don't write anything in the class. You will not be able to listen to what I am saying. Just listen, and then you will get the PDF in the class in the Google Drive. Okay? इदानीं वयम् अभ्यासं कुर्मः. हीना भगिनी आदौ भवती एव प्रारम्भं करोतु. हीना भगिनी, मनस् प्लस चञ्चलम्. अनम्यूट भवन्तु आदौ. अनम्यूट भवन्तु. हीना भगिनी. मनस्सञ्चलम्. अस्तु. हीना भगिनी, पुनः एकवारं. मनश्चञ्चलम्. हाँ, विवृणोतु कृपया. डिफाइन. हाउ डू यू अराइव एट द मनश्चञ्चलम्? तस्य स्थाने शकारः भवति, श्चुत्वं भवति, स्तोः शुनास्तुः सूत्रेण कारणे मनश्चञ्चलं भविष्यति. अत्र दन्तसकारः पूर्ववर्णः अस्ति, तस्य योगेन तेन योगेन सह चवर्गः अस्ति. अत्र चवर्गवर्णः. सो सकारस्य शकारः तालव्यषकारः आदेशः. आम्, दन्तस्य सकारस्य तालव्यषकारः भवति. मनश्चञ्चलम्. तेन कारणे मनस चञ्चलम्. उत्तमम्. धन्यवादः. भगवत् प्लस जपः. भगवत् प्लस जपः. कः का वदति? कुमुद् भगिनी वदतु.
तकारस्य तकारस्य स्थाने जकारादेशः भवति। नहीं, आप डायरेक्ट जंप मत करिए, सोचिए, स्टेप सोचिए क्या क्या है। स्तोः स्तूना नहीं नहीं, पहले क्या होगा, पहले क्या होगा, सबसे पहले देखिए क्या है, झल वर्ण है कि नहीं है वो देखिए, उसके बाद में कौन सा वर्ण है वो देखिए। भगवत तकार आहे हाँ, कामेश्वरी महोदय ना, कुमुद भगिनी, स्थाने ज भवति, जस्तु संधि प्रथमं भवति। तो एक एक डिफाइन करिए कैसे होता है बताइए। भगवत तवर्ग है, तवर्ग का पहला लेटर वो झल वर्ण है, और तवर्ग झल वर्ण है वो एंड में है, पदांते अस्ति, पदांते झल वर्ण अस्ति तर्हि केन सूत्रेण जष्ट्वम आदेशः। झलाम सूत्र जशो सूत्र तृतीयवर्ण। झलाम सूत्र जशो याद है आपको, झलाम जसोन्ते। झलाम जशो अंते, तो कब होता है झल को अंत झल में, को- अंत में होने से जश आदेश होता है। तो भगवत ये एक पद बन गया, तकार है वो झल वर्ण है और अंत में है, तो क्या झलाम आदेश होगा, जश, जश जस मतलब, जश मतलब तृतीय वर्ण, तृतीय वर्ण। तो भगवत का क्या होगा, द भगवद। भगवत झलाम जसोन्ते सूत्रेण तकारस्य तवर्गीये तृतीय व्यंजन आदेशः भवति, भूत्वा भगवत् जपः भवति। अनन्तरं पुनः आप जो जो बोलते जाएंगे मैं टाइप करता जाऊंगा। भगवत् जप एव भवति। पक्का लॉक किया जाए। क्या लिखे हैं यहाँ पर, भगवत् जपः अनन्तरं स्तुत्वम् अपि भवति। हाँ, तरीक क्या हो बदती, सुत्वम भवती तरीक, कौन बोलेगा कि सुत्वम होगा, क्या होगा बताइए सुत्वम में। स्तुत्वम् अनन्तरं जकार जकार एव अस्ति। हाँ, स्तुत्वम् किस, नहीं, आप सुत्व होकर के क्या होगा बताइए। उस टेंशन लेने की बात नहीं है कि मुझे नहीं आता इस वक्त, ऐसा कुछ नहीं है। आप सबसे पहले देखिए हम लोग ने क्या किया, पहले सबसे पहले झल वर्ण है और वो एंड में है, भगवत शब्द पकड़िया, भगवत को हम लोग ने झल वर्ण होने से कारण में एंड में है, झलाम झशो अंते सूत्र से हम लोग ने भगवद किया, ठीक है। भगवत की अब हम लोग द को देखते फिर हैं, ज बनाया तो हो गया। हाँ, द को झ, अब त उसके को बाद में द बनाया, फिर द हाँ, त को को द बनाया, ठीक है, बना दिया। अब द उसके बाद बनाया। में देखेंगे क्या है, मृदु व्यंजन है या कर्कश व्यंजन है, मृदु व्यंजन है। मृदु व्यंजन है, तो मृदु व्यंजन में अब कौन सा वर्ग का व्यंजन व्यंजन बताइए, वर्ण है कौन सा वर्ग का है। तकार तकार का है, तथा अरे तृतीय आप उसके बाद वाला देखिए, दकार का है तथा द। हे भगवान, भगवत छोड़िए, अब जप हमें जकार है वो कौन सा वर्ग का है, चवर्ग है। हाँ, तो चवर्ग का वर्ग है ना, तो चवर्ग के बाद में यदि तवर्ग का आने से क्या होता है, स्तुत्वम होता है। हाँ, तो शुत्वम किसमें होता है, शुत्वम होने से परिवर्तनम किसमें होता है, परिवर्तनम दो स्थान, षष्ठी, दो स्थान। परिवर्तन मतलब परिवर्तन किसका होता है, जो दंत सकार और तालव्य सकार है उसी में परिवर्तन होता है ना, स्तोहो लिखा हम लोग, षष्ठी पकड़ा है ना, स्तोहो, दो सकार स्थाने, दो स्थाने। स्तोहो, तो स्तु के हो स्थान में परिवर्तन होगा, वो कहीं पर भी हो, आगे हो या पीछे हो। अब जप है वो चवर्ग वर्ण है, तो वो सबसे अब शुत्वम करेगा,
तो क्या होगा? ओहो इष्टुनाचु सूत्रेण ज दकारस्य स्थाने जकार जकारः भवति। समझ में आया आपको? महोदय वृद्धिव्यञ्जन भवतु। ओहो इष्टुनाचु समझ में आया आपको? महोदय अवगतम्। सतीश महोदय भवान भागं वोढुम् इच्छति? च यज् प्लस नः। सतीश महोदय। ज्ञानंबाल महोदय। नमस्ते महोदय। नमस्ते, स्वागतम्। यज् अधिकं नः ये जकारः तावर्गः चावर्गः परे नकारः तावर्गः योगे जकारस्य स्थाने यज्ञः इति भवति। जकारस्य स्थाने भवति वा? नकारस्य नकारस्य अन्य कोऽपि मा वदतु। यज्ञः नकारस्य स्थाने यज्ञः इति भवति। ञकारः पञ्चमवर्णः भवति। किं भवतु? यज् प्लस नः। अत्र जकारः अस्ति चवर्गस्य वर्णः, तस्मात् अनन्तरं तवर्गवर्णः अस्ति। परिवर्तनं कुत्र भवेत्? तवर्गवर्णे एव परिवर्तनं भवेत् खलु? तो यज् अस् और ञ, नकार का ञकार, विसर्ग ठीक है? संयोग। समझ में आ रहा है सबको? आम। पद्मावली भगिनी स्वागतम। आं महोदय। नमस्ते महोदय। नमस्ते। नकार ज्ञकार भवति। नकारस्य स्थाने ञकारादेशः। ज्ञा में पहले ज्ञकार लिख के बाद में जकार लिखते नीचे, कैसा वैसा क्यों करते? तो यज्ञ में पहले जकार है ना, जकार ऊपर रहना है। ये संयुक्त वर्ण ऐसे ही लिखा जाता है। ये है यही चीज, यही है। अब जब उसको आप जोड़ेंगे तो संयुक्त वर्ण हो जाता है, तो उसको ऐसे ही लिखा जाता है यज्ञ करके। देखिए अपने आप ही चेंज हो गया यज्ञ। समझ में आ रहा है सबको? आम। आं महोदय। चलच्चित्रम वदतु। ज्योति भगिनी स्वागतम। विवृणोतु कृपया। नमस्ते महोदय। नमस्ते। चलत् इति पूर्वपदस्य अन्तिमाक्षरं तावर्गमस्ति। परवर्णः चकारः अस्ति, अतः तावर्गस्य परिवर्तनं भवति चकार चावर्ग। चलच्चित्रम् इति भवति महोदय। नहीं, आप एक स्टेप भवती एकं सोपानं त्यक्तवती। किं तत् सोपानं? किं? You have missed one step. अहं वदामि। अस्तु अस्तु अस्तु। जलां जशोन्ते इति सूत्रेण आदौ जस्त्वमेव भवति, अतः चलत् इति चलद् तृतीयवर्णः भवति। चलद् चलद्। And then तदनन्तरं चित्रं चकारः परवर्णः। अत्र चत्वं भवति वा? भवति वा? न भवति। किं लिखामि? आदौ चकारः तृतीयवर्णस्य चावर्गस्य तृतीयवर्णः चकारः आगच्छति, तदनन्तरं चर्त्वं
उक्त्वा चत्वमेव किल किं करेक्ट लिखामि? करेक्ट ये परवर्णः कर्कशवर्णः अस्ति अतः चत्वं भवति हा तर्हि मया किं लिखितव्यम् अत्र? चल तकारमेव कस्य वर्गस्य प्रथमवर्णः भवतु अत्र? चा वर्गस्य चलद् अनन्तरं चा वर्गस्य तृतीयवर्णः चकारः आगच्छति पुनः तदनन्तरं प्रथमवर्णः चलच् इति भवति अवगच्छन्ति वा सर्वे? जो आं महोदय। चित्रम चलच्चित्रं चलच्चित्रम्. धन्यवादः It is not directly converted like you have said. These are the steps you have to follow. ओके आम् तकारः अस्ति चलत् चित्रम् आदौ जष्ट्वं भवेत् चलत् चित्रम् then श्चुत्वं भवेत् चलत् चित्रम् then चत्वं भवेत् चलत् चित्रम्. So these are the steps you have to follow. You directly cannot convert takar to chakar. अस्तु महोदय गुणिञ्जय उर्मि मजेठिया महोदय. गुणिञ्जय. नमो नमः. नमो नमः. गुणिञ्जय. न वर्णस्य तथदधन आगच्छति तर्हि गुणिञ्जय न द्विवारं ज स्थाने न. ज स्थाने न कृतम्? No, first you न identify. स्थाने. You first identify which are the letters, stu or stu. What are the letters you want to change? Which is the stu letter? What is the stu letter? First you identify. अत्र किं भवितव्यं? स्तु लेटर कः, स्तु वर्णः कः, ष्चु वर्णः कः? Can you identify? सुवर्ण. जो सूत्र है स्तोहो श्चुना श्चुहु, ये सूत्र है. तो हम लोग क्या बोलते हैं? स्तु वर्ण कौन सा है और ष्चु वर्ण कौन सा है? आप कृपया वीडियो खोलेंगे क्या? मेरा प्रश्न समझ में आ रहा है आपको? जी. हाँ वदामि वा? न स्थाने न द्विवारं न भविष्यति. मेरा बात आप समझिए उर्मी जी. मैं बोल रहा हूँ कि कैसे आपको बोलना पड़ेगा. आप ऐसा नहीं बोल सकते ये के स्थान में आता है. सभी को मालूम है कि होता है, लेकिन आपको प्रक्रिया मालूम है कि नहीं, मुझे वो जानना है. इसमें स्तु कौन सा है और ष्चु कौन सा है, ये तो आपको आइडेंटिफाई करना पड़ेगा ना जी. नहीं तो सूत्र कैसे लगाएंगे आप? इसमें स्तु वर्ण कौन सा है और ष्चु वर्ण कौन सा है? भवान् वदतु तर्हि अहं ज्ञातुं शक्नोमि. आप हथियार मत फेंक दीजिए. अब शांति से. और पद्मावती भगिनी वदतु. अत्र स्तु वर्णः कः, ष्चु वर्णः कः? तु वर्णः नकारं सर. सो पूर्व पदस्य अन्तिम वर्ण नकारम् अस्ति. तत्तु तस्य वर्णः भवति. नकारः अस्ति. नकारः स्तु वर्णः. नेक्स्ट परपदस्य प्रथमवर्णः जकारम् अस्ति. अद् इष्चु वर्णस्य वर्णः भवति. अनेन योगेन नकारं ज्ञा, दट् इस् चकारस्य अन्तिमवर्ण
So nakaram will change into nya plus jaya. There is no samyuktaksharam. Nya plus ja, nothing happens. So simply you write it guning jaya. उर्मी जी समझ में आया आपको? जी मेरा तदपि भवान् प्रश्न एकवारं पुनः देखिए, आप गुजराती हैं? हाँ जी अच्छा देखिए, मैं गुजराती में समझाता आपको. हम लोग આપણે પહેલા શું કરવાનું કે પહેલા સ્તુ વર્ણ જોવાનો અને સ્ચુ વર્ણ જોવાનો. સૂત્ર છે સ્તોહો સ્ચુના સ્ચુહુ. તો સ્તોહો એટલે શું અને સ્ચુહુ એટલે શું? બરોબર. હવે દંત સકાર અને તવર્ગ અને તાલવ્ય શકાર અને ચવર્ગ તો શુત્વમ થાય ને. હવે આપણે અહીંયા આપણે જોઈએ નકાર છે એ સ્તુ વર્ણમાં આવે છે, તવર્ગનો પંચમ લેટર, અને જકાર છે એ ચ વર્ગનો તૃતીય લેટર, ચ છ જ. સો આને હિસાબે તમારું શુત્વમ થાય છે. અને પરિવર્તન ક્યાં થાય? પરિવર્તન હંમેશા દંત સકાર અને તવર્ગમાં જ થાય. તો આપણે તવર્ગનો પંચમ લેટર એટલે આપણે પાંચમા લેટરને પરિવર્તન કર્યો ચ વર્ગનું પંચમ લેટર, ચ છ જ જ ઞ. તો નકારનો ઞકારમાં પરિવર્તન એટલે ગુણિંજય. ગુણિંજય. સમજાણો? जी Sir, this third letter conjunct consonant should be written as gnakara. Gnanam naka gna gna. It is not This written. is different. If ja is before and nya is after, then you can use make it a sanyukta letter as nya. But if it is nya is before, you cannot make it as nya because it is a reverse process. If jakara is followed by nakara, so we have a Jakara followed by gnakara. this is nya. Nya. But if nyakara is followed by jakara, so we cannot say it's jya. It is just a sanyukta a letter. And samyukta letter and gnakara is ऊपर लिखते हैं, जकारा नीचे लिखते हैं. Yes. मगर पिछले भी ऐसे लिख के उल्टा कर दिया. हाँ, पहले जब जकार आगे था और नकार बाद में था, तो हम लोग ने पहले दोनों को मिला करके ञ करके किया था. लेकिन यहाँ पर यकार आगे है, तो उसको हम लोग चेंज नहीं कर सकते, परिवर्तन नहीं कर सकते उसका स्थान. ओके सर. इट इज जस्ट लाइक आप क्ष लीजिए, ठीक है? उसको आप कैसे लिखेंगे? क क्ष, ये है. बट हाँ, तो आप ये और क होने से आप उसको क्ष नहीं बोल सकते. Okay. Shakara and kakara, you cannot say ksha. Okay, sir. Okay. Similarly, it's a jakara and nyakara is nya. Jakara is not nya. धन्यवाद सर. धन्यवाद. सूरज गुणिन दानिम भगवत शक्ति. भगवत शक्ति. भगवत शक्ति कः वदति? अहं वदामि, प्रयत्न करोमि. वद. भगवत् तो स्थाने तो शुत्वम् अस्ति न, तो शकार अस्ति तो च्युत्वम्. तो स्थाने प्रथम जस्ट दो भवति, भगवद् शक्ति. ये
भगवत शक्ति जस्त्वम भवति भगवद। भगवत किया मैंने। हाँ, तो तो स्थाने दकार आगच्छति। पहिल्यांदा अब भग भगव तो स्थाने चकार आगच्छति। अच्छा, हाँ पहले मुझे जकार लिखना है। हाँ क्यों? जस तो नहीं होगा? हाँ, पहले जस्त्व दकार हो गया और बाद में। हाँ, अब तो लिखने दीजिए पहले मुझे। हाँ, अब बताइए क्या होगा। हाँ, तो तदनंतरम भगवत दो स्थाने चकार आगच्छति। चकार तो दो तो कौन सा आना चाहिए? ना शकार ये खर वर्ण अस्ति ना। नहीं, वो बाद के बाद है। पहले आप एक एक साथ में पकड़िए, एक साथ में मत सब पकड़ के चलिए। गो स्टेप बाय स्टेप। हाँ, तो जो आगच्छति जो। हाँ, भगवत कैसे आया? तृतीय वर्ण तृतीय वर्ण तवर्ग का तृतीय वर्ण हम वर्ग से। लोग ने हाँ, शुत्वम तृतीय वर्ण। किया अभी। हाँ शुत्वम किया अभी। हाँ, ठीक है, शुत्वम। कॉरस्पॉन्डिंग चेंज। हाँ, अब बताइए अब क्या होगा। और चर्तव शक्ति में शकार है वो खर खर वर्ण है। वर्ण है ना आगे, हाँ। इसलिए चर्तव आ जाएगा। चो आ जाएगा भगवत शक्ति। ठीक है, हाँ, सबको समझ में आ रहा है? हाँ महोदय। सच्चित सच्चित। ये भी ऐसा होगा। हाँ, कौन बोल रहा है? पल्लवी जी, भवती वदतु। श्रूयते वा पल्लवी जी? आर कोठाई महोदय महोदय। अहं वदामि। हाँ, आर कोठाई महोदय महोदय वा। नमस्ते नमस्ते। नमस्ते, वदतु। सत् अधिकं चित्। तत् तत्र प्रथमं जश्त्वं भवति, अतः तृतीय सद् अधिकं चित्। अनन्तरं परवर्गः छ वर्गः भवति, अतः शुत्वं भवति छत् चित्। किं कर्तव्यं मया? किं लिखितव्यं? प्रथमं दकारस्य स्थाने किं लिखितव्यं मया? दकारः भवति। दकारस्य स्थाने किं भवेत्? शुत्वं भवति। हाँ, तर्हि शुत्वं भूत्वा किं भवतु? इच् सच्चित्। च न। Dakara is a third letter. So we have to have a corresponding third letter of cha varga. अस्तु, सज्चित्। Saj chit. Now each Jalan Joshi become Kharisha Chatvam. Chatvam. Each bhavati. Sachit. Okay. Mahodaya. चर्तवम। Sachit. ता दा बन जाना जत्वम है, जस्त्वम है। इसमें दा जा बन जाना, दा जा बन जाना कौन सा त्वम है। फर्स्ट चेंज ता दा बन जाना जस्त्वम है। दकार जकार बन जाना। इसमें कौन सा वाली बात कर रहे हैं? ये सच्चित वाला के बारे में बात कर रहा हूँ। हाँ, सच्चित का पहले दकार बना, वो जश्त्व से बना बाय डिफॉल्ट। हाँ, तो दकार जकार बन गया
वो हाँ, तो दकार के में। बाद में चवर्ग है, तो तवर्ग के स्थान में यदि योग में चवर्ग आता है तो तवर्ग में परिवर्तन होता है, तो कॉरस्पॉन्डिंग थर्ड बोले लेटर शुत्व संधि है। शुत्व संधि आज होकर पढ़े के थे शुत्व संधि। चवर्ग का थर्ड लेटर ज थर्ड लेटर। हाँ, जा चा बन जाना शुत्व संधि है। हाँ, दकार का और दा जकार जा बन शुत्व जाना, संधि। दा जा बन जाना चत्वम लास्ट। नहीं नहीं, हाँ। लास्ट में चत्वम हुआ है, ज है वो शुत्वम है, हाँ इससे यहाँ परिवर्तन हुआ वो शुत्वम है। हम लोग कॉरस्पॉन्डिंग चेंज करते हैं, थर्ड लेटर ऑफ तवर्ग इज चेंजिंग टू द थर्ड लेटर ऑफ चवर्ग, तो कॉरस्पॉन्डिंग चेंज। करस्पॉन्डिंग है वो जत्वम है। वो जस्तो। फर्स्ट लेटर करेंगे तो वो चत्वम हो जाएगा। हाँ, तो सज जकारा is the third letter of chavarga. Now we are converting that into the first letter of chavarga by chartvam. So sach chit, sachit. Understood? धन्यवाद महोदय, धन्यवाद महोदय। धन्यवादः महोदय। चलिए, उद्जीवनम। कौन बोलेगा? वेंकटरामन महोदय। अहं वदामि महोदय। हाँ, कः वक्तुमिच्छति? लक्ष्मी भगिनी वदतु। विच वन महोदय? उद प्लस जीवनम। राइट साइड का देखो। हाँ, यही है, आप मैंने राइट साइड में आपको अलग से लिख करके दिया है, उद्जीवनम। जीवनम already Jashwam is there, so we need not change anything. Takaraka tavarga third letter and paravarnaka vandu paravarnaka sutva chakarasya third letter kramena चवर्गस्य तृतीय वर्णः तृतीय वर्ण कुज। so stoho stuna सूत्रेण तकारः चकारस्य तृतीय वर्णः भवति उज् चकारः भवति उज्जीवनम् एव। इदानीं जकारः इति अस्माभिः द्रष्टव्यं, किं भवति परे? जकारः कि खर्वर्ण अस्ति वा? न, मृदुव्यञ्जन। मृदुव्यञ्जनम् अस्ति, अतः चर्तुं न शक्यते अत्र। उज्जीवनमेव। उज्जीवनम्। इदानीं कः वदति? अहं प्रयत्नं करोमि वा महोदय? पद्मावली भगिनी वदतु। स्वागतम्। एतत् प्लस ज्ञात्वा परवर्णः ज्ञात्वा चुवर्णः पूर्ववर्णः स्तुवर्णः अस्ति। स्तु स्थाने एतज् ज्ञात्वा इति तकारस्य जकारः भवति, एतत् ज्ञात्वा इति आगच्छति। सम्यक्, एतत् ज्ञात्वा। उत्तमम्। तर्हि वयं वर्गस्य समापनं कुर्मः। सन्धिं कर्तुं तत् ज्ञात्वा एकः प्रश्नः अस्ति वा? अवशिष्टः अस्ति तत् अस्तु, भवन्तः सर्वे जानन्ति इति एव।
आम् प्रयत्नं सर्वाणि उदाहरणानि कर्तव्यानि इति आवश्यकता नास्ति। महोदय आम्। वयं सन्धिम् अग्रिमे वर्गे विभजामः खलु। तर्हि अस्य वर्गस्य विरामं कुर्मः। अस्मिन् वर्गे कापि शङ्का अस्ति चेत् वदन्तु। Mahodaya, all these screens send in WhatsApp.